सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम्। मूक पंचशती शतकम् 1 आर्या शतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणश्रीनिपाशम् कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकजं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्चायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्निकुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमणया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यम् इन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चीगतम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चीरत्नविभूषाम् कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन अंकितशङ्करदेहाम् अङ्कुरितोरोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते
मांसलकुचभारमन्दगमनेन मध्ये काञ्चिमनो मे मनसिजसाम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गहनदहनहोतृमयीं अम्बुमयीं इन्दुमयीं अम्बाम् अनुकम्पम् आदिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पम् पीनस्तनबरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्तरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीताकुचसीम्नि शाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्द्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरी कम्पायाः पुरमतनं पुलकनिचुलितं कुरुते तणिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेकं तटसीमणिकम्पायाः तरुणिमसर्वस्वम् आद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पशरं सविदसीम्निकम्पायाः अद्राक्षम् आतयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलैः संसृतकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिकं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीकेलनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः येन शिशो दीर्घलोचनं येन परिपन्ति सन्ततं भजताम् एकाम्रनाथजीवितम् एवं पददूरमेकमवलम्बे स्मयमाणमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषी काञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायस्सारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपतं शम्भुसुकृतसंभारैः अङ्कितकचेन केनचित् अन्दङ्करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम्
ऊरीकरोमि सन्ततम् ऊष्मलपालेन लालितं पुंसा उपकम्पमुचितकेलनम् उर्वीदरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसंलापसारयातार्त्यम् पुञ्जितकरुणमुदञ्चित शिञ्जितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्ति शम्भोः लोचनयुगलेन लेह्यमाणायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पूरुषतृतये त्रेधा पुरन्द्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्देहि आदाराद्यम्बुजेषु विचरन्तीम् आदारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयां यन्तः शशधर कलयाङ्कितमौलिममलचिद्वलयाम् आलयामागमपीठी निलयां वलयाङ्कसुन्दरीमम्बां शर्वादिपरमसाधक गुर्वाणीताय कामपीठजुषे सर्वाकृतये शोणिम गर्वायास्मै समर्प्यते हृदयं समया सान्द्यमयूकैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यं जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी वन्दोयति भवति पुनः सिन्दूरम्बस्सु बम्भ्रमीति शिला कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वं शिव शिव पश्यन्ति समं श्रीकामाक्षि कटाक्षिताः पुरुषाः विपिनं भवनम् अमित्रं मित्रं लोष्टं च युवतिबिम्बोष्टं कामपरिपन्ति कामिनी कामेश्वरि कामपीठमध्यगते कामदुगा भवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षीम् अधिकाञ्चीकेलिलोलैः अखिलागमयन्त्रमन्त्रतन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इंदुरवि मण्डलकुचा बिन्दुवियन्नाद परिणता तरुणी
शम्पालतासवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधसिराम् ऐक्षिपिपाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्ची निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीम् अतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारदौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्णीं पञ्चाशदर्णकल्पित मदशिल्पां त्वां नमामि कामाक्षी आदिक्षन्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगतां तुष्यामि हर्षितस्मर शासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां दुनोतु नः प्रतिभा यूनाकेनापि मिलद्देहा स्वाहा सखायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नं दग्धषडद्वारण्यं दरदलितकुसुम्बसंवृतारुण्यं कलये नवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चिवर्धमानाम् अतुलां करवाणि पारणाम् अक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम् बाणश्रेणीपाशकार्मुक पाणिममुं कमपि कामपीठगतं येन दर कोणचूडं शोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैः बिम्बादरचुम्बिमन्दहासमुखी संवादकरी तमसाम् अम्बाजागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यं रक्ष्योऽस्मि कामपीठी लासिकया गणकृपाम्बुराशिकया श्रुतियुवति कुन्तली मणि मालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये
चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे मूर्तिमती मुक्तिबीजे मूर्ध्निस्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकं वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमतन पुण्यकोटि पुञ्जित कविलोकसूक्तिरसदाटी मनसि मम कामकोटि विहरतु करुणा विपाकपरिपाटी कुटिलं चटुलं पृतुलं मृदुलं कचनयन जगनचरणेषु अवलोकितम् अवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्यङ्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं कमपि परशिवोल्लासं विद्ये विधातृविषये कात्यायनी कालिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवतीं मालिनि महेशचालिनि काञ्ची केलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु देशिक इति किं शङ्के तत्तादृक्तवनुतरुणिमोन्मेषः कामाक्षी शूलपाणेः कामागमसमययज्ञदीक्षायां वेतण्डकुम्भडम्बर वैतण्डिककुचभरार्तमध्याय कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलमस्मद् अनुकूलां परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहं परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणं दग्धमदनस्य शम्भोः प्रतीयसीं ब्रह्मचर्यवैदग्धीं तव देवी तरुणिमश्रीं चतुरिमपाकोणचक्षमे मातः मदजलतमालपत्रा वसनितपत्राकरादृतकणित्रा विहरति पुलिन्दयोषा गुञ्जाभूषा पणीन्द्रकृतवेषा अङ्केषु किनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविदेम्ब भैरव मण्डलिनी श्रवसि शङ्खकुण्डलिनी प्रणतजनतापवर्गा कृतबहुसर्गा ससिंहसंसर्गा कामाक्षी मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवणचलद्वेतण्डा समरोदण्डा दुतासुरशिखण्डा देवी कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा उर्वीधरेन्द्रकन्ये दर्वीभरितेन भक्तपूरेण गुर्वीम् अकिञ्चनार्तिं कर्वी कुरुषे त्वमेव कामाक्षी ताडितरिपुपरिपीडन भयहरण निपुणहलमुसला क्रोडपति भीषणमुखीं क्रीडसि जगति त्वमेव कामाक्षी स्मरमतनवर्णलोला मन्मथहेला विलासमणिशाला कनकरुचि चौर्यशीला त्वमम्बबाला कराब्जधृतमाला विमलपटी कमलकुटी
पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची कुङ्कुमरुचिपिङ्गम् असृक्पङ्किलमुण्डालिमण्डितं मातः जयति तव रूपदेयं जपपटपुस्तकवराभयकराब्जं कनकमणिकलितभूषां कालाय सकलहशीलकान्तिकलां कामाक्षी शीलये त्वां कपालशूलाभिरामकरकमलां लोहितिमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्चीसीमां च केऽपि कामाक्षी जलधि द्विगुणितहुतबः दिशादिनेश्वर कलाश्विनेयदलैः नलिनैर्महेशि गच्छसि सर्वोत्तरकरकमलदलममलं सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःसृण्या अपवर्गसौधवलभी आरोहन्त्यम्बकेऽपि तव कृपया अन्तरपि बहिरपि त्वं जन्तुततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानं खलमञ्जुळवागणुमित गलपञ्जरगतशुकग्रहौत्कण्ठ्यात् अम्बरदनाम्बरं ते बिम्बफलं शम्बरारिणान्यस्तम् जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेश दयिते जय जय चिद्गगनकौमुदीदारे जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेश दयिते जय जय चिद्गगनकौमुदीदारे आर्याशतकं भक्त्या पठताम् आर्या कृपा कटाक्षेण निस्सरति वदनकमलात् वाणी पीयूषधोरणी दिव्या आर्याशतकं भक्त्या पठताम् आर्या कृपा कटाक्षेण निस्सरति वदनकमलात् वाणी पीयूषधोरणी दिव्या इति आर्याशतकं सम्पूर्णम्। श्रीगुरुभ्यो नमः।